Jai Jai Shri Sudarshana. This is Sri Kamasikashtakam, step 4. Shriman Venkatanatharya Kavitarkika Kesari Vedantacharya Varyo Me Sannidhattam Sadarhriti Shrutiramuttaram Bhagam Vegavatyascha Dakshinam कामादधिवसञ्जीयात् कश्चिदद्भुतकेसरी श्रुतीनामुत्तरं भागं वेगवत्याश्च दक्षिणं कामादधिवसञ्जीयात् कश्चिदद्भुतकेसरी श्रुतीनामुत्तरं भागं वेगवत्याश्च दक्षिणं कामादधिवसञ्जीयात् कश्चिदद्भुतकेसरी तपनेन्द्वग्निनयनः तापानपचिनोतु नः तापनीयरहस्यानां सारः कामासिका हरिः तपनेन्द्वग्निनयनः तापान् अपचिनोतु नः तापनीयरहस्यानां सारः कामासिका हरिः तपनेन्द्वग्निनयनः तापान् अपचिनोतु नः तापनीयरहस्यानां सारः कामासिका हरिः आकण्ठमादिपुरुषं कण्ठीरवमुपरि कुण्ठितारातिं वेगोपकण्ठसङ्गात् विमुक्तवैकुण्ठबहुमतिमुपासे आकण्ठमादिपुरुषं कण्ठीरवमुपरि कुण्ठितारातिं वेगोपकण्ठसङ्गात् विमुक्तवैकुण्ठबहुमतिमुपासे आकण्ठमादिपुरुषं कण्ठीरवमुपरि कुण्ठितारातिं वेगोपकण्ठसङ्गात् विमुक्तवैकुण्ठबहुमतिमुपासे बन्धुमखिलस्य जन्तोः बन्धुरपर्यङ्कबन्धरमणीयम् विषमविलोचनमीडे वेहवती पुलिनकेलिनरसिंहम् बन्धुमखिलस्य जन्तोः बन्धुरपर्यङ्कबन्धरमणीयम् विषमविलोचनमीडे वेगवती पुलिनकेलिनरसिंहम् बन्धुमखिलस्य जन्तोः बन्धुरपर्यङ्कबन्धरमणीयम् विषमविलोचनमीडे वेगवती पुलिनकेलिनरसिंहम् स्वस्थानेषु मरुद्गणान् नियमयन् स्वाधीन सर्वेन्द्रियः पर्यङ्कस्थिरधारणा प्रकटित प्रत्यङ्मुखावस्थितिः प्रायेण प्रणिपेदुषां प्रभुरसौ योऽहं निजं शिक्षयन् कामानातनुतात् अशेषजगतां कामासिका केसरी स्वस्थानेषु मरुद्गणान् नियमयन् स्वाधीन सर्वेन्द्रियः पर्यङ्कस्थिरधारणा प्रकटित प्रत्यङ्मुखावस्थितिः प्रायेण प्रणिपेदुषां प्रभुरसौ योगं निजं शिक्षयन् कामानातनुतात् अशेषजगतां कामासिका केसरी स्वस्थानेषु मरुद्गणान् नियमयन् स्वाधीन सर्वेन्द्रियः पर्यङ्कस्थिरधारणा प्रकटित प्रत्यङ्मुखावस्थितिः प्रायेण प्रणिपेदुषां प्रभुरसौ योगं निजं शिक्षयन् कामानातनुतात् अशेषजगतां कामासिका केसरी विकस्वरनखस्वरुक्षतहिरण्यवक्षस्थली निरर्गलविनिर्गलद्रुधिरसिन्धुसन्ध्यायिताः अवन्तु मदनासिका मनुजपञ्चवक्त्रस्य मां
अहं प्रथमिका मिथः प्रकटिता हवा बाहवः विकस्वरनखस्वरुक्षतहिरण्यवक्षस्थली निरर्गलविनिर्गलद्रुधिरसिन्धुसन्ध्यायिताः अवन्तु मदनासिका मनुजपञ्चवक्त्रस्य माम् अहं प्रथमिका मिथः प्रकटिता हवा बाहवः विकस्वरनखस्वरुक्षतहिरण्यवक्षस्थली निरर्गलविनिर्गलद्रुधिरसिन्धुसन्ध्यायिताः अवन्तु मदनासिका मनुजपञ्चवक्त्रस्य माम् अहं प्रथमिका मिथः प्रकटिता हवा बाहवः सटापटलभीषणे सरभसाट्टहासोद्भटे स्फुरत्कृधि परिस्फुटद्भ्रुकुटिकेऽपि वक्त्रे कृते कृपाकपटकेसरिन्दनुजडिम्भदत्तस्तना सरोजसदृशा दृशा व्यतिभिषज्यते व्यज्यते सटापटलभीषणे सरभसाट्टहासोद्भटे स्फुरत्कृधि परिस्फुटद्भ्रुकुटिकेऽपि वक्त्रे कृते कृपाकपटकेसरिन्दनुडदिम्बदत्तस्तना सरोजसदृशा दृशा व्यतिभिषज्यते व्यज्यते सटापटलभीषणे सरभसाट्टहासोद्भटे स्फुरत्कृधि परिस्फुटद्भ्रुकुटिकेऽपि वक्त्रे कृते कृपाकपटकेसरिन्दनुजडिम्बदत्तस्तना सरोजसदृशा दृशा व्यतिभिषज्यते व्यज्यते त्वयि रक्षति रक्षकैः किमन्यैः त्वयि च रक्षति रक्षकैः किमन्यैः इति निश्चितधीश्रयामि नित्यं जृहरे वेहवती तटाश्रयं त्वाम् त्वयि रक्षति रक्षकैः किमन्यैः त्वयि च रक्षति रक्षकैः किमन्यैः इति निश्चितधीश्रयामि नित्यं नृहरे वेगवती तटाश्रयं त्वाम् त्वयि रक्षति रक्षकैः किमन्यैः त्वयि च रक्षति रक्षकैः किमन्यैः इति निश्चितधीश्रयामि नित्यं नृहरे वेगवती तटाश्रयं त्वाम् इत्थं स्तुतः सहृदिहाष्टभिरेष पद्यैः श्रीवेङ्कटेशरचितैस्त्रिदशेन्द्रवन्द्यः दुर्दान्तघोरदुरितद्विरदेन्द्रभेदी कामासिका नरहरिर्वितनोतु कामान् इत्थं स्तुतः सकृदिहाष्टभिरेष पद्यैः श्रीवेङ्कटेशरचितैस्त्रिदशेन्द्रवन्द्यः दुर्दान्तघोरदुरितद्विरदेन्द्रभेदी कामासिका नरहरिर्वितनोतु कामान् इत्थं स्तुतः सकृदिहाष्टभिरेष पद्यैः श्रीवेङ्कटेशरचितैस्त्रिदशेन्द्रवन्द्यः दुर्दान्तघोरदुरितद्विरदेन्द्रभेदी कामासिका नरहरिर्वितनोतु कामान् कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः श्रीमते निगमान्तमहादेशिकाय नमः।